श्रियो निवासो यस्यौरा पानपात्रम् मुखम् दृशाम् बाहवो लोकपालानाम् सारङ्गाणाम् पदाम्बुजम् सितात् पत्रव्यजनैरुपस्कृत प्रसूनवर्षे रविवर्षितः पथे पिशङ्गवासावनमालया बभौ घनो यथार्कोड्डुपचापवैद्युतेः प्रविष्टस्तुम् गृहम् पित्रौ परिष्वक्ता स्वमातृभिः ववन्दे शिरसा सप्त देवके प्रमुखा मुदा तापुत्रमाङ्कमारोप्य स्नेहस्नुतपयोधराः हर्ष विह्वलितात्मान शशिचुन्निर्त्रजर्जले अथा विशत स्वभवनम् सर्वकामानमनुत्तमम् प्रसादायत्र पत्नीनाम् सहस्राणि च 16 पत्न्यपतिम् प्रोष्य गृहानुपागतम् विलोक्य सञ्जात मनोह महोत्सवा उत्तस्थुरारात् सहसासनाशनात् साकम् प्रतिर्वेडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावा परिरेभिरे पतिम् निरुद्धमप्यास्रवदम्बुनेत्रयो विलज्जतेनाम् भृगुवर्यक्वेक्लवात् यद्यप्यसौ पार्श्वगतो रहो गत तथापि तस्याङ्घ्रियुगम् नवम् पदे पदे काविरमेत्तत्पदा चलापि यत्सेन्न जहाति कर्हि चेत् एवम् नृपाणाम् क्षितिभार जन्मना मक्षौहणेभे परिवृत्ततेजसाम् विधाय वैरम् स्वसनौ यथानलम् मिथो वधेनो परतो निरायुध स एष नरलोकेऽस्मिन् नवतीर्णा स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दाम भावपिशुनाम वल्वल् गुहास्थ व्रीडावलोकनिहतो मदनोऽपि यासाम् सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्तेन्द्रियम् विमथितुम् कुहकैर्न शेकुः तमयम् मन्यते लोको यसङ्गमपि सङ्गिनम् आत्मोपन्येन मनुजम् व्याप्रणवानम् यतो बुधः एतदेशनमीशस्य प्रकृतिस्थोऽपि तद्गुणै न युज्यते सदात्मास्थे यथा बुद्धिस्तदाश्रया तम् मे निरेबला मूढा स्त्रैणम् चानुव्रतम् रहः अप्रमाणविदो भर्तो ईश्वरम् मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने कृष्णद्वारका प्रवेशो नाम 11 अध्यायः। अथ 12 परीक्षित का जन्म। शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशिष्णोरुतेजसा उत्तराया हतो गर्भ एषेनाजीवितः पुनः तस्य जन्म महाबुद्धे कर्माणि च महात्मनः निधनम् च यथैवासेत् सप्रेत्य गतवान् तथा यदिदम् श्रोतुमिच्छामो गदितुम् यदि मन्यसे ब्रूहि न श्रद्दधानानाम् यस्य गानमदाच्छुकः। सूत उवाच अपेपलद्धर्मराजा पितृवधरञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदा प्रथमो लोका महिषी भ्रातरो मही जम्बुद्वीपाधिपत्यम् यः यशश्च त्रिविधम् गतम् किम् ते कामासुरस्पार्ह मुकुन्द मनसो द्विजाः अदिजन्नुर्मुदम् राज्ञ क्षुदितस्य यथेत्तरे मातुर्गर्भगतो वीर सतदा भृगुनन्दन ददर्श पुरुषम् किञ्चित् दह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रममलम् स्फुरत्पुरटमौलिनम् अपोच्य दर्शनम् श्यामम् तडिद्वाससमच्युतम् श्रीमद्दीर्घचतुर्बाहम् तप्तकाञ्चनकुण्डलम् क्षतज्जाक्षम् तदा पाणिम् आत्मना सर्वतो दिशम् परिभ्रमन्तमुलकाभम् भ्रामयन्तम् गदाम् मुहुः अस्त्रतेजस्व गदया निहारमिव गोपतिः विदमन्तम् सन्निकर्षे पर्यक्षतक इत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुब्विभुः मिषतो दशमास्यस्य तत्रैवान्तर्ददे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये जज्ञे वंशधर पाण्डो भूया पाण्डुरिवोजसा तस्य प्रेतमना राजा विप्रेर्धौर्मकृपादिभिः जातकम् कारयामास वाच हित्वा च मङ्गलम्
हिरण्यं गामहिं ग्रामान् हस्त्यश्वान् नृपतिर्वरान् प्रादास्त्वन्नं च विप्रेभ्य प्रजातीर्थे स तीर्थवित् तमोचुर्ब्राह्मणास्तुष्टा राजानं प्रसयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभ दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषे रातो वोऽनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्सवाः भविष्यति न सन्देहो महाभागवतो महान्। युधिष्ठिर उवाच अप्येष वञ्चान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता स्विद्यसा साधुवादेन सत्तमाः ब्राह्मणा ऊचुः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिव मानवः ब्रह्मण्य सत्यसन्धश्च रामो दाशरथिस्तथा एष दाता शरण्यश्च यथा ह्यौषि नरशिभिः यशो वितनिता स्वानाम् दोष्यन्तिरिव यज्वनाम् धन्विनामग्रणीरेष तुल्यश्चार्जुनयोद्वयो हुताश इव दुर्धर्ष समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेभ्यो हिमवान्निव ततिक्षुर्वसुदेवासो सहिष्णु पितराबिव पितामह समसाम्ये प्रसादे गिरिशोपमः आश्रय सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्तिदेव इवोदारो ययातिरिव धार्मिकः धृत्या बलिसमकृष्णे प्रह्लाद इव सद्ग्रहः आहतिर्षोश्वमेधानां वृद्धानां पर्युपासकः राजर्षीणां जनहिता शास्ता चोत्पदगामिनां निग्रहेता कलेरेष भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युम् द्विजपुत्रोपसर्जितात् प्रपश्यत् उपसृत्य मुक्तसङ्गपदं हरेः जिज्ञासितात्मयायामो मुनिर्व्याससुतादसो हित्वेदं नृपगङ्गायां यास्यत्या कुतो भयम् इति राज्ञ उपादिश्य विप्रा जातककोविदाः लब्धा पचितया सर्वे प्रतिजग्मो स्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत् नरेष्विह स राजपुत्रो बवृधे आशु शुक्ल इवोड्डुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्वहम् यक्षमाणो स्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धधनौ दद्यात् वन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरुच्युतचोदिताः धनं प्रहेणमाजन्नो रुदिच्छान्दसि भूरिशः तेन संवृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधस्त्रिभिर्भीतो यज्ञे समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचन मासान् सुहृदां प्रियकाम्यया ततो राज्ञाभ्यनुज्ञात कृष्णाया सह बन्धुभिः ययो द्वारवतीं ब्रह्मन् सार्जुनो यदुभिर्भृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने परीक्षितजन्माद्युत्कर्षो नाम 12 अध्यायः। अथ 9वाध्यायः प्रारभ्यते। युधिष्ठिर का भीष्म जी के पास जाना और भगवान श्री कृष्ण की स्तुति करते हुए भीष्म जी का प्राण त्याग करना। सूत उवाच इति भेता प्रजाद्रोहात् सर्वधर्म विवत्सया ततो विनशनं प्रागात् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदस्वै स्वर्णभूषितै अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्लर्षे रथेन सधनञ्जयः सतैर्व्यरोचत नृप कुबेर इव गुह्यकै दृष्ट्वा निपतितं भूमौ दिव्यश्च्युतमिवाम्बरम् प्रणेमो पाण्डवा भीष्मम् सानुगा सह चक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुम् भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः
बृहदश्वो भरद्वाज सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमद स्त्रितो गृत्समदो स्थितः कक्षीवान् गौतमोत्रिश्च कौशिकोत सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यरूपेता आजग्मु कश्यपाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसेनां जगदीश्वरम् हृदिस्थं पूजयामास माययोपात्तविग्रहम् पाण्डुपुत्रानुपासेनान् प्रस्रय प्रेम सङ्गतान् अव्याचष्टानुरागास्त्रे अन्धे भूतेन चक्षुषा अहो कष्टमहो न्यायम् यद्योऽयम् धर्मनन्दनाः जीवितुम् नार्हत क्लिष्टम् विप्रधर्माच्युताश्रयाः संस्थिते तीरथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहुन् क्लेशान् प्राप्ता तोकवते मुहुः सर्वम् कालकृतम् मन्ये भवताम् च यदप्रियम् सपालो यद्वशे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिवृकोदरः कृष्णोऽस्त्रे गाण्डिवम् चापम् सुहृत्कृष्णस्ततो विपत् न हस्य कर्हिचिद्राजन् पुमान् वेदविधिस्थितम् यद्विज्ञासया युक्ता मुह्यन्ति कवयोऽपिः तस्मादिदम् दैवतन्त्रम् व्यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षात् आद्यो नारायण पुमान् मोहैन्मायया लोकम् गूढश्चरति वृष्णिषु अस्यानुभावम् भगवान् वेदगुह्यतमम् शिवः देवर्षि नारद साक्षात् भगवान् कपिलो नृप यम् मन्यसे मातुलेयम् प्रियम् मित्रम् सुहृत्तमम् अकरो सचिवम् दूतम् सौहृदाथत सारथिम् सर्वात्मना समदृशो यद्वयस्यानहङ्कृते तत्कृतम् मतिवैषम्यम् निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितम् यन्मे संस्तुत्यज साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्य मनो यस्मिन् वाचा यन्नाम कीर्तनम् त्यजन् कलेवरम् योगे मुच्यते कामकर्मभिः सदैव देवो भगवान् प्रतीक्षताम् कलेवरम् यावदिदम् हि नोम्यहम् प्रसन्नः सारुणलोचनोल्लस नखाम्बुजो ध्यानपथश्चतुर्भुज सूत उवाच युधिष्ठिरस्तदा कर्ण्य शयानम् शरपञ्जरे अपृच्छद्विविधान् धर्मान् नृणेषाम् चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णम् यथाश्रमम् वैराग्यरागोपादिभ्याम् अम्नाम्नो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् रथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मम् प्रवदतस्तस्य सकाल प्रत्युपस्थितः यो योगिनश्छन्दमृत्यौ वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गिरः सहस्रणे विमुक्तसङ्गम् मन आदिपौरुषे कृष्णे लसत्पेतपटे चतुर्भुजे पुरस्थिते मेलिदृग्व्यधारयत् विशुद्धया धारणया हता शुभ तदीक्षये वाशुगता युधव्यध निवृत्त सर्वेन्द्रियवृत्तिविभ्रमम् स्तुष्टावजन्यम् विसृजन् जनार्दनम् श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुङ्गवे विभूम्ने स्वसुखमुपगते क्वचिद्वर्ह हर्तुम् प्रकृतिमुपेयुष यद्भव प्रवाहः त्रिभुवनकमनम् तमालवर्णम् कविकरकौरवराम्बरम् दधाने वपुरकलकुलावृताननाब्जम् विजयसखे रतिरस्तु मे नवद्या युधितुरगरजो विद्धुम्र विश्वक कचलुलितश्रमवाद्यलङ्कृतास्ये मम निशितशतैर्विद्युद्यमान क्वच विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखि वचो निशम्य मध्ये निजपरयोर्बलयोरथम् निवेश्य स्थितवति परसैनिकायुरक्षणा
हृतवति पार्थ सखेरतिर्ममास्तु व्यवहितपृतनामुखां निरीक्ष स्वजनवदाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्ययाय चरणरति परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा मृतमधिकर्तुमर्प्लुवो रथस्थ धृतचरणरो अभ्यच्चलाद्गुः हरिरिवहन्तुमिबं गतोत्तरीय शितविशिखहतो विशीर्णदंशः क्षतजपरिप्लुता आततायिनो मे प्रसवमविसरार मद्वदार्थम् स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आततोत्रे धृतहयरश्मिनि तच्छृणीक्षणीये भगवति रतिरस्तु मे मुमूर्षो यमिह निरीक्ष हता गता स्वरूपम् ललित गति विलास बलगुहास प्रणय निरीक्षण कल्पितोरुमानाः कृतमनोर्कृतवत्य उन्मदान्धा प्रकृतिमगनन् किल यस्य गोपवध्व मुनिगण नृपवर्ज्य सङ्कुलिन्त सदसि युधिष्ठिर राजसूय एषाम् अर्हणमुपपेद एक्षणीयो मम दृशि गोचर एष आविरात्मा तमिमहजम् शरीरभाजाम् हृदि हृदि दिष्टितमात्मकल्पितानाम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विधूतभेदमोहः सूत उवाच कृष्णम् एवम् भगवते मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्ताश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मम् ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीम् वयांसीवदिनात्यये तत्र दुन्दुभयो निर्दुर्देवमानववादिताः सशंसु साधवो राज्ञाम् खात्पेतु पुष्पवृष्टयः तस्य निर्हरणादेने सम्परे तस्य भार्गव युधिष्ठिराकारयित्वा मुहूर्तम् दुःखितोऽभवत् तुष्टुमुर्मुनयो हृष्टा कृष्णम् तद्गुह्यनामभिः ततस्ते कृष्णहृदया स्वाश्रमान् प्रययोः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयम् पितरम् स्वान्त्वयामास गान्धारीम् च तपस्विनीम् पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यम् धर्मेण पितृपेतामहम् विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम 9मोऽध्यायः।